श्रीगणेशाय नमः। श्रीलक्ष्मीकवचम् विनियोगः। ॐ अस्य श्री लक्ष्मीकवचस्तोत्रस्य श्री ईश्वरो देवता, अनुष्टुप् छन्दः, श्रीलक्ष्मीप्रीत्यर्थे पाठे विनियोगः। ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः, नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी, रमापत्नी तु प्रत्यङ्गे सदावतु क्षमेश्वरी, विशालाक्षी योगमाया कौमारी चक्रिणी तथा, जयद्दात्री धनदात्री पाशाक्षमालिनी शुभा, हरिप्रिया हरिरामा जयङ्करी महोदरी, कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी, जयङ्करे महारौद्रे सिद्धिदात्रे शुभङ्करे, सुखदा मोक्षदा देवी चित्रकूटनिवासिनी, भयं हरतु भक्तानां भवबन्धं विमुच्यतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः, त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। पुत्रो लभते पुत्र, धनार्थे लभते धनं, मोक्षार्थे मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं, वन्ध्या च गर्भिणी भवेत्, धारयेद्यपि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतं भक्त्या स एव विष्णुवद्भवेत्, मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छावयेद्यति, सर्वपापविमुक्तस्तु लभते परमां गतिम्। सङ्कटे विपदे घोरे तथा च गहने वने, राजद्वारे च नौकायां तथा च रणमध्यतः। पठनात् धारणाद्दस्य जयमाप्नोति निश्चितम्, अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यते। सुपुत्रं लभते सा तु दीर्घयुष्कं यशस्विनं, शृणुयाद्य शुद्धबुद्ध्या द्वैमासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धात् विमुच्यते, मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि। रोगी रोगाद्विमुच्येत पठनान्मासमध्यतः, लिखित्वा भूर्जपत्रे च अथवा ताळपत्रके। स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित्, शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि। नमस्ते श्रीशिवाय कुलाराध्या कुलेश्वरी, कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या त्वां कुलाम्बा कुलरक्षिणी, वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्ति समुद्भूता त्वया हि कुलस्वामिनी, विश्ववन्द्यां महाघोरां त्राहि मां शरणागतः। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी, भक्तानुग्रहकारिणी। कुलदेवी नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी कुलवृद्धि करे माता त्राहि मां शरणागतम्। चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां कुलगौरवाम्। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धि कुले जातः प्रसन्ना कुलेश्वरे। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। कुलदेवी महाभागे कुलाद्रे कृतकेतने प्रसन्ना भव मह्यं त्वं कुलदेवी नमोऽस्तु ते। सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जगत्पापहरे देवी त्राहि मां शरणागताम्। सौम्यरूपे घोररूपे चण्डरूपे नमोऽस्तु ते। विश्वे रूपे नमस्तुभ्यं त्राहि मां शरणागताम्। बुद्धिं देहि यशो देहि जयं देहि द्विषो जहि मूढतां हर मे देवी त्राहि मां शरणागताम्। ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी। रमापत्नी तु प्रत्यङ्गे सदावतु क्षमेश्वरे विशालाक्षी योगमाया कौमारी चक्रिणी तथा। जयद्दात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करे महोदरे। कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयङ्करे महारौद्रे सिद्धिदात्रे शुभङ्करे। सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुच्यतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। पुत्रो लभते पुत्र धनार्थे लभते धनं मोक्षार्थे मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद्यपि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतं भक्त्या स एव विष्णुवद्भवेत् मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छावयेद्यदि सर्वपापविमुक्तस्तु लभते परमां गतिम्। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः। पठनात् धारणाद्दस्य जयमाप्नोति निश्चितं। अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि। सुपुत्रं लभते सा तु दीर्घयुष्कं यशस्विनं शृणुयाद्य शुद्धबुद्ध्या द्वैमासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धात् विमुच्यते। मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि। रोगी रोगाद्विमुच्येत पठनान्मासमध्यतः। लिखित्वा भूर्जपत्रे च अथवा ताळपत्रके। स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि। नमस्ते श्री शिवाय कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या त्वां कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्ति समुद्भूता त्वया हि कुलस्वामिनी विश्ववन्द्यां महाघोरां त्राहि मां शरणागतः। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी कुलवृद्धि करे माता त्राहि मां शरणागतम्। चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां कुलगौरवाम्। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत्। तस्य वृद्धि कुले जातः प्रसन्ना कुलेश्वरे कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा। अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। कुलदेवी महाभागे कुलाद्रे कृतकेतने प्रसन्ना भव मह्यं त्वं कुलदेवी नमोऽस्तु ते। सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जगत्पापहरे देवी त्राहि मां शरणागताम्। सौम्यरूपे घोररूपे चण्डरूपे नमोऽस्तु ते। विश्वे रूपे नमस्तुभ्यं त्राहि मां शरणागताम्। बुद्धिं देहि यशो देहि जयं देहि द्विषो जहि मूढतां हर मे देवी त्राहि मां शरणागताम्। ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः। नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी। रमापत्नी तु प्रत्यङ्गे सदावतु क्षमेश्वरी। विशालाक्षी योगमाया कौमारी चक्रिणी तथा। जयद्दात्री धनदात्री पाशाक्षमालिनी शुभा। हरिप्रिया हरिरामा जयङ्करी महोदरे। कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी। जयङ्करे महारौद्रे सिद्धिदात्रे शुभङ्करे। सुखदा मोक्षदा देवी चित्रकूटनिवासिनी। भयं हरतु भक्तानां भवबन्धं विमुच्यतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। पुत्रो लभते पुत्र धनार्थे लभते धनं मोक्षार्थे मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद्यपि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतं भक्त्या स एव विष्णुवद्भवेत् मृत्युव्याधे भयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छावयेद्यदि सर्वपापविमुक्तस्तु लभते परमां गतिम्। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः। पठनात् धारणाद्दस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि। सुपुत्रं लभते सा तु दीर्घयुष्कं यशस्विनं शृणुयाद्य शुद्धबुद्ध्या द्वैमासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धात् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि। रोगी रोगाद्विमुच्येत पठनान्मासमध्यतः लिखित्वा भूर्जपत्रे च अथवा ताळपत्रके। स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित् शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि। नमस्ते श्रीशिवाय कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या त्वां कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्ति समुद्भूता त्वया हि कुलस्वामिनी विश्ववन्द्यां महाघोरां त्राहि मां शरणागतः। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी कुलवृद्धि करे माता त्राहि मां शरणागतम्। चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां कुलगौरवाम्। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धि कुले जातः प्रसन्ना कुलेश्वरे। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा। अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। कुलदेवी महाभागे कुलाद्रे कृतकेतने प्रसन्ना भव मह्यं त्वं। कुलदेवी नमोऽस्तु ते। सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जगत्पापहरे देवी त्राहि मां शरणागताम्। सौम्यरूपे घोररूपे चण्डरूपे नमोऽस्तु ते। विश्वे रूपे नमस्तुभ्यं त्राहि मां शरणागताम्। बुद्धिं देहि यशो देहि जयं देहि द्विषो जहि मूढतां हर मे देवी त्राहि मां शरणागताम्। ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी। रमापत्नी तु प्रत्यङ्गे सदावतु क्षमेश्वरे विशालाक्षी योगमाया कौमारी चक्रिणी तथा। जयद्दात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करे महोदरे। कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयङ्करे महारौद्रे सिद्धिदात्रे शुभङ्करे। सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुच्यतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तिताम्। भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। पुत्रो लभते पुत्र धनार्थे लभते धनं मोक्षार्थे मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद्यपि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतं भक्त्या स एव विष्णुवद्भवेत् मृत्युव्याधे भयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छावयेद्यदि सर्वपापविमुक्तस्तु लभते परमां गतिम्। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः। पठनात् धारणाद्दस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि। सुपुत्रं लभते सा तु दीर्घयुष्कं यशस्विनं शृणुयाद्यः शुद्धबुद्ध्यात् द्वैमासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धात् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि। रोगी रोगाद्विमुच्येत पठनान्मासमध्यतः लिखित्वा भूर्जपत्रे च अथवा ताळपत्रके। स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित् शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि। नमस्ते श्रीशिवाय कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या त्वां कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्ति समुद्भूता। त्वया हे कुलस्वामिनी। विश्ववन्द्यां महाघोरां त्राहि मां शरणागतः। त्रैलोक्यहृदयं शोभे देवे त्वं परमेश्वरे। भक्तानुग्रहकारिणी कुलदेवे नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी। कुलवृद्धि करे माता त्राहि मां शरणागतम्। चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी। प्रकटितां सुरेशानी वन्दे त्वां कुलगौरवाम्। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत्। तस्य वृद्धि कुले जातः प्रसन्ना कुलेश्वरे। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा। अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। कुलदेवी महाभागे कुलाद्रे कृतकेतने। प्रसन्ना भव मह्यं त्वं कुलदेवी नमोऽस्तु ते। सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते। जगत्पापहरे देवी त्राहि मां शरणागताम्। सौम्यरूपे घोररूपे चण्डरूपे नमोऽस्तु ते। विश्वे रूपे नमस्तुभ्यं त्राहि मां शरणागताम्। बुद्धिं देहि यशो देहि जयं देहि द्विषो जहि। मूढतां हर मे देवी त्राहि मां शरणागतम्। ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः। नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी। रमापत्नी तु प्रत्यङ्गे सदावतु क्षमेश्वरे। विशालाक्षी योगमाया कौमारी चक्रिणी तथा। जयद्दात्री धनदात्री पाशाक्षमालिनी शुभा। हरिप्रिया हरिरामा जयङ्करे महोदरे। कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी। जयङ्करे महारौद्रे सिद्धिदात्रे शुभङ्करे। सुखदा मोक्षदा देवी चित्रकूटनिवासिनी। भयं हरतु भक्तानां भवबन्धं विमुच्यतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः। त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। पुत्रो लभते पुत्र धनार्थे लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत्। धारयेद्यपि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतं भक्त्या स एव विष्णुवद्भवेत्। मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छावयेद्यदि सर्वपापविमुक्तस्तु। लभते परमां गतिम्। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः। पठनात् धारणाद्दस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि। सुपुत्रं लभते सा तु दीर्घयुष्कं यशस्विनं। शृणुयाद्यः शुद्धबुद्ध्यात् द्वैमासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धात् विमुच्यते। मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि। रोगी रोगाद्विमुच्येत पठनान् मासमध्यतः। लिखित्वा भूर्जपत्रे च अथवा ताळपत्रके। स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित्। शृणुयात् धारयेद्वापि पठेद्वा पाठयेदपि। नमस्ते श्री शिवाय कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या त्वां कुलाम्बा कुलरक्षिणी। वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्ति समुद्भूता त्वया हि कुलस्वामिनी। विश्ववन्द्यां महाघोरां त्राहि मां शरणागतः। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी। भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी। कुलवृद्धि करे माता त्राहि मां शरणागतम्। चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी। प्रकटितां सुरेशानी वन्दे त्वां कुलगौरवाम्। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत्। तस्य वृद्धि कुले जातः प्रसन्ना कुलेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा। अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। कुलदेवी महाभागे कुलाद्रे कृतकेतने। प्रसन्ना भव मह्यं त्वं कुलदेवी नमोऽस्तु ते। सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते। जगत्पापहरे देवी त्राहि मां शरणागताम्। सौम्यरूपे घोररूपे चण्डरूपे नमोऽस्तु ते। विश्वे रूपे नमस्तुभ्यं त्राहि मां शरणागताम्। बुद्धिं देहि यशो देहि जयं देहि द्विषो जहि। मूढतां हर मे देवी त्राहि मां शरणागतम्।